अस्त्रवाराही ध्यानम्। नमस्ते अस्त्रवाराही वैरिप्राणापहारिणी गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः शत्रुरूपाण्पशून् हत्वा आसु मांसं च भक्षय वाराही त्वां सदा वन्दे वन्त्ये च अस्त्रस्वरूपिणी। नमस्ते अस्त्रवाराही वैरिप्राणापहारिणी गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः शत्रुरूपाण्पशून् हत्वा आसु मांसं च भक्षय वाराही त्वां सदा वन्दे वन्त्ये च अस्त्रस्वरूपिणी। नमस्ते अस्त्रवाराही वैरिप्राणापहारिणी गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः शत्रुरूपाण्पशून् हत्वा आसु मांसं च भक्षय वाराही त्वां सदा वन्दे वन्त्ये च अस्त्रस्वरूपिणी। मंत्रः ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ओम
फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा
ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही
हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं पट् स्वाहा। ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे
फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट्
कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा ॐ फट् फट् मृत्युरूपे फट् फट् कालरूपे फट् फट् अस्त्रवाराही हुं फट् स्वाहा।